श्रीगणेशाय नमः अत श्रीदिव्यः परादक्षमापनस्तोत्रम् ॐ न मन्त्रं नो यन्त्रं तदपि च न जाने स्तुतिमहो न ध्यानं ध्यानम् तदपि च न जाने स्तुतिकथा न जाने मून्त्रास्ते तदपि च न जाने विलापनम् परं जाने मातस्त्वदनुशरणम् क्लेश हरणम् विधेरज्ञानेना विहरेणालसतया विधेया तव चरणयोर्याच्युतिरभूत् जननि सकलोद्धारिणि शिवे पुत्रो जायीता क्वचिदपि कुमाता न भवति पृथिवीभ्याम् पुत्रास्ति जननि बहव सन्ति सरला परं ते सामध्ये वीरतरलोऽहं तव सुत मदीयोयं त्यागः समुचितमिदं तव शिवे पुत्रो जायेत क्वचिदपि कुमाता न भवति जगन् मातर मातस्तव चरणसेवानरचिता नवादन्तं देवी द्रविणामापि भूयस्तवमया तथापि त्वं स्नेहं मयि निरुपमं

प्रदिकमपनि तु वयसि दामि चेन्नमातस्तव यदि कृपा नापि भविता निरालं बोलम्बोदरजननिकं नयामि शरणम् स्वपा को जल्पा को भवती मधुपा कोपमगीरा को विरति चिरं कौडि करकैः तवापर्णे कर्णे विसति मनोवर्णे फलमिदम् जनाको जानीते जनि ते जननि जपनि यं जपविधोचिताभस्मालिपो गरलमसनम् पटधरो जटाधारी कण्ठे भुजगपति जगपतिहारी पशुपति कपाली भो ते सो भजति जगदि शकपदविं भवानि त्वत्पाणि ग्रहणपरिपाठीफलमिदम् न मोक्षस्याकाङ्क्षा भवावि भवाञ्छापि च न मे न विज्ञानापेक्षा सुखेच्छापि न अतस्त्वां संयाचे जनानि जननं यातु मम वै व्रणानि रुद्राणि शिव शिव भवानीति जपत नारादितासि विधिना विविधोपचारे किं दृप्तचिन्तनपरिर्नकृतम् वचोभिः स्यामे त्वमेव यदि किञ्चन मयि अनाथे धत्से कृपामुचितमं वपरन्तवेवा आपत्सुमग्नः स्मरणं त्वदीयम् करोमि दुर्गे करुणाणवैसि न वैसि तक्षटत्वं मम भावुयथा सुदात्र शारदा जननी स्मरन्ती जगदम्ब विचित्रमन्त्र किम् परिपूर्णा करुणास्ति चेन्मयि अपराधपरम् परापरम् नहि माता समुपेक्षते सुतम् मत्समः पात्केनास्ति पापाग्नित्वत्समा नहि एवम् ज्ञात्वा महादेवी यथा योग्यं तथा एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरुहु आ